సబ్స్క్రైబ్ అండ్ శేర్ మై చానల్ సుదర్శన శ్రీగరుభ్యో నమ ఋణవిమోచనస్తోత్రము సింధూరవర్ణం ద్విభుజం గణేశం లంబోదరం పద్మదే నివిష్టం బ్రహ్మాదిదేవై పరిసేవ్యమానం सिद्धैर्यतं तं प्रणमामि देवं सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धयेः सदैव पार्वतीपुत्रहरुणनाशं करोतु मे वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती ऋणनाशं करोतु मे हिरण्यकस्य पस्यादीनां पदार्थे विष्णुनार्चितः सदैव पार्वती ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रहरुणनाशं करोतु मे तारकस्य अवधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रकरेणुगणेशो हि पूजितश्च विशुद्धयेः सदैव पार्वतीपुत्रहरुणनाशं करोतु मे शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रहरुणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रहरुणनाशं करोतु मे ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् पठन्तोयं महामन्त्रः सार्धपञ्चदशाक्षरः రుణములు నశింపచేసి దారిద్ర్యాన్ని నిర్మూలింపచేసే ఈ స్తోత్రమును ఎవరు ఒక వారం రోజుల పాటు ప్రతిరోజు పఠిస్తారో వారికి సంవత్సర కాలంలో కష్టాలు తొలగి కుబేరుని అనుగ్రహాన్ని పొందుతారు శుభం సబ్స్క్రైబ్ అండ్ షేర్ మై ఛానల్ సుదర్శన